ॐ श्री दुर्गायै नमः। अध श्री दुर्गा सप्तशती षष्ठोऽध्याय। जानम् ॐ नागादीश्वरविष्टरां फणिफणोत्तं सोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इच्छाकर्ण्यवचो देव्या स दूतोऽमर्षपूरित समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट् तत सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनासु त्वं स्वसैन्यपरिवारित तामानय बलाद्दुष्टां केशाकर्षणविह्वलां तत्परित्राणद कश्चिद्यदि वोत्तिष्ठते पर स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचन वृतः षष्ट्या सहस्राणामसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयो न चेत्प्रीत्याज्या भवति मद्भर्तारमुपैष्यति ततो बलान्नयां येष केशाकर्षणविह्वलां। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृत बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचन हुङ्कारेणैव तं भस्मसा चकाराम्बिका ततः अधक्रुद्धं महासैन्यमसुराणां तदाम्बिका ववर्ष सायकैस्तीक्ष्णैस्तदा शक्तिपरस्वदैः ततो दुतसटं कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहन कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्राम्य चादरेणान्यान् स जगान महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तदा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरस कृतास्तेन तदा परे पपौ च रुधिरं कोष्ठादन्येषां दुतकेसर क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिना ततः चुकोप दैत्याधिपति शुम्भ प्रस्फुरितादर
आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामदाम्बिकाम् ॐ नमश्चण्डिकायै इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुम्भनिशुम्भसेनानी धूम्रलोचनवधो नाम षष्ठोऽध्यायः।